योधो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैः समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः अगस्त्योवाच राम राम महाबाहो शृणु मुख्यं सनातनम् येन सर्वा नरीन् वत्सा समरे विजयस्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिकवस्थितिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साज्याश्विनो मरुतो मनुः वायुर्वह्निप्रजापाना ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्या खगः पूषा कवस्तिमान् सुवर्णसदृशो भानु स्वर्णरेखा दिवाकरः हरिदश्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुत्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भस्थिरास्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनाथस्तमो भीतिः ऋग्ययुः समुपारकः घनवृष्टिरपामित्रो विञ्जवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विश्वो महातेजा रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणां दीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हत्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय आदित्यवत्ससे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय जेवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वक्नये विश्वकर्मणे नमस्तमोभिविघ्नाय रवये लोकसाक्षिणे नाशयत्येष भूतं तदेव श्रुतु प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्त्यभूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदात् सकृतवस्येव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वाण्येष रविप्रभुः ये नमापत्यकृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषत् कसति नावसीदति राघवः पूजयस्वनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जित्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागच्छो जगाम च यथागतम् एतत् कृत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य त्वासु परं हर्षमवाप्नुवान् त्रिराचर्मशुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य दुष्टात्मा युद्धाय समुपागमतु सर्वयत्नेन महता वदे तस्य दृढो भवतु अधरविरवदत् निरीक्ष्य रामं मुदितमनाः परमं प्रकृष्यमानः निशिचरपदि संक्षयं विदित्वा सुरगणमध्यगतो वचस्वरेति ओं भास्कराय विद्महे महाच्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् ओं भास्कराय विद्महे महाच्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात्।